स्वादयन्निव सर्वेषां त्रयन्तार्थं सुदुर्ब्रह्म स्तोत्रयामास योगीन्द्रः तं वन्दे यामुनाह्वयम् नमो नमो यामुनाय यामुनाय नमो नमः नमो नमो यामुनाय यामुनाय नमो नमः यत्पदाम्बोरुहध्यान विद्वस्ता शेषकल्मषः वस्तुतामुपयोतो अहं यामुनेयं नमामि तम् कान्तस्ते पुरुषोत्तमः पणिपतिशय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी कान्तस्ते पुरुषोत्तमः फणिपतिशय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजसदयित त्वत्ता सदासी गणः श्रीरित्येव च नाम ते भगवति ब्रूमः कथं त्वां वयम् कान्तस्ते पुरुषोत्तमः फणिपतिशय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजसदयित त्वत्ता सदासी गणः श्रीरित्येव च नाम ते भगवति ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मनैव त्वद्वल्लभोऽपि प्रभुः नालं मातुमियत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथ दयिते दान्ते दयान्ते विदन् ईषत्वत्करुणानिरीक्षणसुधा सन्दुक्षणा द्रक्ष्यते नष्टं प्राप्तदलापत त्रिभुवनं सम्प्रत्यनन्थोदयं श्रेयो नक्तरविन्दलोचनमन कान्ताप्रसादादृते संसृत्यक्षरवैष्णवाद्वसुतृणां सम्भाव्यते कर्हिचित् शान्तानन्दमहाविभूतिपरमं यद्ब्रह्मरूपं हरे मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तानि आहुस्वैरनुरूपरूपविभवै गाढोपगूढानि ते शान्तानन्दमहाविभूतिपरमं यद्ब्रह्मरूपं हरे मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तानि आहुस्वैरनुरूपरूपविभवै गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशित्रीं वन्दे वरदवल्लभाम् आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशित्रीं वन्दे वरदवल्लभाम् श्री आळवन्दा तिरुवडिगळे शरणं श्रीलक्ष्म्यै नमः श्रीमते नारायणाय नमः।